श्रीगुरुभ्यो नमः। हरिः ॐ। सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। सहस्रशीर्षं देवमित्यादेः द्वादशर्चस्य सूक्तस्य नारायण ऋषिः श्रीमन्नारायणाख्यः परमात्मा देवता अनुष्टुप् छन्दः श्रीरामकृष्णप्री।